श्रीकनकधारास्तोत्रम् अंगं हरिपुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपाप्रणिहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षाम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्देवरोदरसहोदरमिन्दिरायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बाहुवान्तरे मधुजितः श्रितिकौस्तुभेया हारावलेव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुलालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्यापतित्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालय कन्यकायाः। दध्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्म धर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाः। इष्टाविशिष्टमतयोऽपि ययादयाद्र दृष्ट्या त्रिविष्टिपपदं सुलभं लभन्ते। दृष्टिः प्रहिष्टिकमलोदरदीप्तरिष्टां पुष्टिं कृपेष्टि मम पुष्करविष्टिरायाः। गिरदेवतीति गरुडाध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु सदपात्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै।
सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि शरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये यड्कटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसै त्वां मुरारी हृदयेश्वरीं भजे सरसिजनलये सरोजहस्ते धवलदमांसुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्धस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारु जलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमली कमलाक्षवल्लभी त्वं करुणापूरतरङ्गितैर्पाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धभाविताशयाः श्रीधनलक्ष्मी स्तोत्रम् श्रीधनदा उवाच देवी देवमुपागम्य नीलकण्ठं मम प्रियां कृपया पार्वती प्राह शङ्करं करुणाकरं श्रीदेव्युवाच ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां दरिद्रधनलोपाय मञ्जस्यैव धनप्रदां श्रीशिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वर उचितं जगदम्बासि तौ भूतानुकम्पया शशितं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं धनदं श्रद्धानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता भूभवाश्च भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं धर्मदे धनदे देवी दानशीले दयाकरे त्वां प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सखमनोमूर्ते प्रसीद प्रणते मयि आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरश्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने
क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छयजमानाय धनं धर्मैकसाधनं मातस्त्वां मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितां कुरु मे शुभे वसुधे वसुधारूपे वसुवासौ वन्दिते धनदे यजमानाय वरदे वरदाभव ब्रह्मण्ये ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रां दरिद्रताव्याधि समनं सुधनप्रदां श्रीकरे शङ्करे श्रीदे प्रसीदमविकिङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेरितां श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवां धनदाय नमस्तुभ्यं निधिपदमाधिपाय च भवन्तु त्वत्प्रसादाम्ने धनधान्यादिसम्पदः। अथ श्रीसूक्ताम् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदुमावह ताम आवह जातवेदु लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवहि श्रीर्मां देवीजुष्मतां कांसोस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताम्यहोपहवे श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणम् अहं प्रपद्ये अलक्ष्यर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षो अथ विल्लवः तस्य फलानि तपसानुदन्तु मायान्तराजास्य बाह्या अलक्ष्मीः उपेतु मां देवशखः कीर्तिश्रमणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे शुत्पिपासामलां ज्येष्ठां मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् ऋणमेग्रहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीं ईश्वरीं सर्वभूतानां ताम्यहोपहवे श्रियां मनसः काममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः कर्मदीनप्रजा भूता मयि सम्भवकर्दम श्रियं वासै मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिघ्नानि चिक्लीतवसमे गृहे निच देवीं मातरं श्रियं वासै मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदुमावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदुमावह ताम आवह जातवेदु लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रियतो भूत्वा जुह्यादाज्यमन्वहम् श्रियः पञ्चदशर्चां च श्रीकामः सततं जपेत् अङ्गं हरिपुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम्
अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपाप्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षाम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्देवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्राम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाहुवान्तरे मधुजितः श्रितिकौस्तुभेया हारावलेव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुलालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतित्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालय कन्यकायाः दध्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म धर्ममपनीय चिराय दूरम् नारायणप्रयणिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययादयाद्र दृष्ट्या त्रिविष्टिपपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तरिष्टां पुष्टिं कृपेष्टि मम पुष्करविष्टिरायाः गिरदेवतीति गरुडाध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु सदपात्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि शरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि
मामेव मातर्निशं कलयन्तु मान्ये। यत्कटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसै त्वां मुरारी हृदयेश्वरीं भजे। सरसिजनलये सरोजहस्ते धवलदमांशुगन्धमाल्यशुभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारु जलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणी ममृताब्धिपुत्रीं। कमली कमलाक्षवल्लभी त्वं करुणापूरतरङ्गितैर्पाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतमं दयायाः। स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धभाविताशयाः। श्रीधनलक्ष्मी स्तोत्रम्। श्रीधनदा उवाच देवी देवमुपागम्य नीलकण्ठं मम प्रियां कृपया पार्वती प्राह शङ्करं करुणाकरम्। श्रीदेव्युवाच ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां दरिद्रधनलोपाय मञ्जस्यैव धनप्रदाम्। श्रीशिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वर उचितं जगदम्बासि तौ भूतानुकम्पया। शशितं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता। भूभवाश भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे त्वां प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम्। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधरं धार्मिकं देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सखमनोमूर्ते प्रसीद प्रणति मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्योः पशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरश्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छ यजमानाय धनं धार्मिकसाधनं
धनं धर्मैकसाधनं मातस्त्वां मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितां कुरु मे शुभे वसुधे वसुधारूपे वसुवासौ वन्दिते धनदे यजमानाय वरदे वरदाभव ब्रह्मण्ये ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रां दरिद्रता व्याधि शमनं सुधनप्रदां श्रीकरे शङ्करे श्रीदे प्रसीदमविकिङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेरितां श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपदमाधिपाय च भवन्तु त्वत्प्रसादाम्ने धनधान्यादिसम्पदः। अथ श्री सूक्ताम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदुमावह ताम आवह जातवेदु लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवहि श्रीर्मां देवीजुष्मतां कांसोस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताम्यहोपहवे श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणम् अहं प्रपद्ये अलक्ष्यर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षो अथ विल्लवः तस्य फलानि तपसानुदन्तु मायान्तराजाश्च बाह्या अलक्ष्मीः उपेतु मां देवशखः कीर्तिश्रमणना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे शुत्पिपासामलां ज्येष्ठां मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् ऋणमेग्रहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीं ईश्वरीं सर्वभूतानां ताम्यहोपहवे श्रियां मनसः काममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः कर्मदीन प्रजाभूता मयि सम्भवकर्दमो श्रियं वासै मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिघ्नानि चिक्लीतवसमे गृहे निच देवीं मातरं श्रियं वासै मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदुमावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदुमावह ताम आवह जातवेदु लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रियतो भूत्वा जुह्यादाज्यमन्वहम् श्रियः पञ्चदशर्चां च श्रीकामः सततं जपेत् अङ्गं हरिपुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया
मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षाम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्देवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकीकरस्थितकनीनिकपक्ष्मनेत्राम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाहुवान्तरे मधुजितः श्रितिकौस्तुभेया हारावलेव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुलालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतित्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः दध्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म धर्ममपनीय चिराय दूरम् नारायणप्रयणिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययादयाद्र दृष्ट्या त्रिविष्टिपपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तरिष्टां पुष्टिं कृपेष्टि मम पुष्करविष्टिरायाः गिरदेवतीति गरुडाध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु सतपात्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि शरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये
यड्कटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसै त्वां मुरारी हृदयेश्वरीं भजे। सरसिजनलये सरोजहस्ते धवलदमांशुगन्धमाल्यशुभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारु जलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणी ममृताब्धिपुत्रीं। कमली कमलाक्षवल्लभी त्वं करुणापूरतरङ्गितैर्पाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतमं दयायाः। स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धभाविताशयाः। श्रीधनलक्ष्मी स्तोत्रम्। श्रीधनदा उवाच देवी देवमुपागम्य नीलकण्ठं मम प्रियां कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्युवाच ब्रूहि वल्लभ साधूनां दरिद्राणां कुटुम्बिनां दरिद्रधनलोपाय मञ्जस्यैव धनप्रदाम्। श्रीशिव उवाच पूजयन् पार्वती वाक्य मिदमाह महेश्वर उचितं जगदम्बासि तौ भूतानुकम्पया। शशितं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम्। धनदं श्रद्धानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता। भूभवाश भवाम्भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे त्वां प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सखमनोमूर्ते प्रसीद प्रणति मयि। आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरश्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छयजमानाय धनं धर्मैकसाधनं मातस्त्वां मे विलम्बेन
दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितां कुरु मे शुभे वसुधे वसुधारूपे वसुवासौ वन्दिते धनदे यजमानाय वरदे वरदाभव ब्रह्मण्ये ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रां दरिद्रताव्याधि समनं सुधनप्रदां श्रीकरे शङ्करे श्रीदे प्रसीदमविकिङ्करे पार्वतीश प्रसादेन सुरेश किङ्करेरितां श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेद्ध्रुवं धनदाय नमस्तुभ्यं निधिपदमाधिपाय च भवन्तु त्वत्प्रसादाम्ने धनधान्यादिसम्पदः। अथ श्री सूक्ताम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदुमावह ताम आवह जातवेदु लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवहि श्रीर्मां देवीजुष्मतां कांसोस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताम्यहोपहवे श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणम् अहं प्रपद्ये अलक्ष्मी नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षो अथ विल्लवः तस्य फलानि तपसानुदन्तु मायान्तराजाश्च बाह्या अलक्ष्मीः उपेतु मां देवशखः कीर्तिश्रमणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे शुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् ऋणमेग्रहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीं ईश्वरीं सर्वभूतानां ताम्यहोपहवे श्रियां मनसः काममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः कर्मदीन प्रजाभूता मयि सम्भवकर्दमो श्रियं वासै मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिघ्नानि चिक्लीतवसमे गृहे निच देवीं मातरं श्रियं वासै मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदुमावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदुमावह ताम आवह जातवेदु लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यु अश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रियतो भूत्वा जुह्यादाज्यमन्वहम् श्रियः पञ्चदशर्चां च श्रीकामः सततं जपेत्।